श्रीमात्रे नमः। ओम श्री गुरुभ्यो नमः। श्री सौंदर्य लहरी श्लोक नंबर 19। मुखं बिंदुं कृत्वा कुचयुगमतस्तस्य ददतः हराद्धं ध्यायेद्यः हरमहिषिते मन्मथकलां स सत्यः संक्षोभं नयति वनिता इध्यति लघु त्रिलोकीमभ्याशु भ्रमयति रवीन्दुस्तनयुगाम्। मुखं बिन्दुं कृत्वा कुचयुगमतस्तस्य ददतः हराद्धं ध्यायेद्यः हरमहिषिते मन्मथकलां स सत्यः संक्षोभं नयति वनिता इध्यति लघु त्रिलोकीमभ्याशु भ्रमयति रवीन्दुस्तनयुगाम्। मुखं बिन्दुं कृत्वा कुचयुगमतस्तस्य ददतः हराद्धं ध्यायेद्यः हरमहिषिते मन्मथकलां स सत्यः संक्षोभं नयति वनिता इध्यति लघु त्रिलोकीमभ्याशु भ्रमयति रवीन्दुस्तनयुगाम्। मुखं बिन्दुं कृत्वा कुचयुगमतस्तस्य ददतः हराद्धं ध्यायेद्यः हरमहिषिते मन्मथकलां स सत्यः संक्षोभं नयति वनिता इध्यति लघु त्रिलोकीमभ्याशु भ्रमयति रवीन्दुस्तनयुगाम्। मुखं बिन्दुं कृत्वा कुचयुगमतस्तस्य ददतः हराद्धं ध्यायेद्यः हरमहिषिते मन्मथकलां स सत्यः संक्षोभं नयति वनिता इध्यति लघु त्रिलोकीमभ्याशु भ्रमयति रवीन्दुस्तनयुगाम्। मुखं बिन्दुं कृत्वा कुचयुगमतस्तस्य ददतः हराद्धं ध्यायेद्यः हरमहिषिते मन्मथकलां स सत्यः संक्षोभं नयति वनिता इध्यति लघु त्रिलोकीमभ्याशु भ्रमयति रवीन्दुस्तनयुगाम्।